ॐ श्रीमहागणाधिपतकै नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ अथ श्रीरेणुकास्तोत्रं परशुरामकृतं श्रीपरशुराम उवाच ॐ नमः परमानन्दे सर्वदेवमयी शुभे अकारादिक्षकारान्तम् मातृका मंत्र मालिनी एक वीरे एक रूपे महा रूपे अरूपिनी अव्यक्ते व्यक्ति गुणातीते गुणात्मिके कमले कमलाभासे हृत्सत प्रक्तर्निकालये नाभि चक्रस्थिते देवी कुंडली तंतुरूपिनी वीरमाता वीरवन्द्या योगिनी समरप्रिये वेदमाता वेदगर्भे विश्वगर्भे नमोऽस्तु ते राममातर्नमस्तुभ्यं नमस्त्रैलोक्यरूपिणि मह्यादिके पञ्चभूता जमदग्निप्रिये शुभे यैस्तु भक्त्यास्तु त ध्यात्वा अर्चयित्वा ते शिवे भोगमोक्षप्रते कामेश्वरी नमोऽस्तु ते नमोऽस्तु ते निरालम्बे परमानन्दविग्रहे पञ्चभूतात्मिके देवी भूतभावविवर्जिते महारौद्रे महाकाये सृष्टिसंहारकारिणि ब्रह्माण्डगोलकाकारे विश्वरूपे नमोऽस्तु ते चतुर्भुजे खड्गहस्ते महाड्डमरुधारिणि शिरःपात्रधरे देवी एकवीरे नमोऽस्तु ते नीलाम्बरे नीलवर्णे मयूरपिच्चधारिणि वनभिल्लधनुर्वामे दक्षिणे बाणधारिणे रौद्रकाये महाकाये सहस्रार्जुनभञ्जने एकं शिरःपुरा स्थित्वा रक्तपात्रे च पूरितम् मृतधारापिबं देवी रुधिरं दैत्यदेहजं रक्तवर्णे रक्तदन्ते खट्कलाङ्गलधारिणे वामहस्ते च खट्वाङ्गं डमरुं चैव दक्षिणे प्रेतवाहनके देवी ऋषिपत्नी च देवते एकवीरे महारौद्रे मालिनी विश्वभैरवी योगिनी योगयुक्ता च महादेवी महेश्वरी कामाक्षी भद्रकाली च हुंकारे त्रिपुरेश्वरे रक्तवक्त्रे रक्तनेत्रे महात्रिपुरसुन्दरी रेणुकासूनुयोगी च भक्तानामभयङ्करी भोगलक्ष्मीर्योगलक्ष्मीर्दिव्यलक्ष्मीश्च सर्वदा कालरात्रि महारात्रि मध्यमां शशिवप्रिये भक्तानां श्रीपते देवी लोकत्रयविमोहिनी क्लीं कारी कामपीठे च ह्रीं कारी च प्रबोध्यता श्रीं कारी च श्रिया देवी सिद्धलक्ष्मीश्च सुप्रभा महालक्ष्मीश्च कौमारी कौबेरी सिंहवाहिनी सिंहप्रेतासने देवी रौद्री क्रूरावतारिणी दैत्यमारी कुमारी च रौद्रदैत्यनिपातिनी त्रिनेत्रा च सूर्यकोटिसमप्रभा खट्किनी बाणहस्ताचारूढा महिषवाहिनी महाकुण्डलिनी साक्षात् कङ्काली भुवनेश्वरी कृत्तिवासा विष्णुरूपा हृदया देवतामया देवमारुतमाता च भक्तमाता च शङ्करी चतुर्भुजे चतुर्वक्त्रे स्वस्तिपद्मासनस्थिते पञ्चवक्त्र महागङ्गा गौरी शङ्करवल्लभा कपालिनी देवमाता कामधेनुस्त्रयोगिनी विद्या एकमहाविद्या श्मशानप्रेतवासिनी देवत्रिगुणत्रैलोक्या जगत्त्रयविलोकिनी रौद्रा वैतालिकम् भावा काली भवानी भववल्लभा काली कपालिनी क्रोधा मातङ्गी वेणुधारिणी रुद्रस्य न पराभूता रुद्रदेहार्धारिणी जया च विजया चैव अजया चापराजिता रेणुकायै नमस्तेस्तु सिद्धदेव्यै नमो नमः श्रियै देव्यै नमस्तेस्तु दीननाथे नमो नमः जयत्वं त्वम् सर्वदेवि ते देवदेवस्य जननि पञ्चप्राणप्रपूरिते त्वत्प्रसादाय देवेशि देवाः क्रन्दन्ति विष्णवे महाबले महारौत्रे सर्वदैत्यनिपातिनि आधारा शक्तिः कुण्डली तन्तुरूपिणि षट्चक्रमने देवी योगिनी दिव्यरूपिणी कामिका कामरक्ता च लोकत्रयविलोकिनी महानिद्रा मध्यनिद्रा मधुकैटभञ्जिनी भद्रकाली त्रिसन्ध्या च महाकाली कपालिनी रक्षिता सर्वभूतानाम् दैत्यानाम् चक्षयङ्करी शरण्यं सर्वसत्त्वानाम् रक्षत्वं परमेश्वरी त्वामाराधयते लोके तेषां राज्यम् च भूतले आषाढे कार्तिके चैव पूर्णे पूर्णचतुर्दशी आश्विने पौषमासे च कृत्वा पूजाम् प्रयत्नतः गन्धपुष्पैश्च नैवेद्यैस्तोषिताम् पञ्चभिः सह यं यम् प्रार्थयते नित्यम् तं तं प्राप्नोति निश्चितं तत्त्वम् मे वरदे देवि रक्ष माम् परमेश्वरी तव वामाङ्कितम् देवि रक्ष मे सकलेश्वरी सर्वभूतोदये देवि प्रसाद वरदे शिवे श्रीदेव्युवाच वरं ब्रूहि महाभाग ज्यम् कुरु महीतले माध्यते लोके भयं कवापी न विद्यते मम मार्गे च आयान्ति भृर्देवी मम सन्निधौ अभार्यो लभते भार्याम् निर्धनो लभते धनम् विद्याम् पुत्रमवाप्नोति शत्रुनाशम् च विन्दति अपुत्रो लभते पुत्रान् बद्धोमुच्येतबन्धनात् कामार्थे लभते कामम् रोगी आरोग्यमाप्नुयात् मम आराधनं नित्यं। राज्यं प्राप्नोति भूतले सर्वकार्याणि सिध्यन्ति प्रसादान्मेन संशयः सर्वकार्याण्यवाप्नोति दीर्घायुश्च लभेत् सुखी श्रीपरशुराम उवाच अत्र स्थानेषु भवताम् अभयम् कुरु सर्वदा यं यम् प्रार्थयते नित्यं तं तं प्राप्नोति निश्चितं प्रयागे पुष्करे चैव गङ्गासागरसङ्गमे स्नानञ्च लभते नित्यं नित्यम् चरणोदकम् इदं स्तोत्रम् नित्यं त्रिसन्ध्यं श्रद्धायान् वितः सर्वान् कामान्नवाप्नोति प्राप्यते परमं पदम् इति श्रीवायुपुराणे परशुरामकृत श्रीरेणुकास्तोत्रम् सम्पूर्णं सर्वे जनाः सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ॐ नमः शिवाय